सर्वेभ्यो नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयस्य साक्षात्कारधारायाम् अद्य वयं विद्यावाचस्पतीनां महामहोपाध्यायानां पद्मश्री विभूषितानाम् आचार्य वेम्पटि कुटुम्बशास्त्रिणां साक्षात्कारं कुर्मः। तेषां कृते भवतां सर्वेषां पक्षतः अहं स्वागतं करोमि। नमस्कारो प्रणमामि। आचार्याः भवतां कृते अत्र साक्षात्कारवेलायां स्वागतम्। अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य समेपि अधिकारिणः, आचार्याः, छात्राः, अन्येपि अनुबन्धिनः भवतां कृते स्वागतं व्याहरन्ति। कुटुम्बशास्त्रिणः, संस्कृतकुटुम्बशास्त्रिणः, आचार्याणाम् अस्मिन्नेव वर्षे पद्मश्री बिरुदेन सम्माननं संजातं। केन्द्रीय संस्कृत विश्वविद्यालयस्य समग्रोऽपि परिवारः एतस्मिन् सन्दर्भे साभिमानं तेषां विषये गौरवम् आवहति, सम्माननं करोति। कुटुम्बशास्त्रिणः अस्माकं परिवारस्य ज्येष्ठाः। पूर्वं राष्ट्रीय संस्कृत संस्थानस्य निदेशकरूपेण एवं तस्य परिणतस्य विश्वविद्यालयस्य कुलपतिरूपेणापि आचार्याः सेवां विदधुः। तेन कारणेन 10 वर्षाणि यावत् अस्याः संस्थायाः मुख्यत्वेन, प्रमुखत्वेन, मार्गदर्शकत्वेन, आचार्याणां सेवया इयं संस्था वर्धिता। अत एव अधुनापि अस्याः संस्थायाः समेऽपि परिजनाः एतान् नितराम् आधमर्णेन स्मरन्ति। तेषां गौरवम् अस्माकं परिवारस्य गौरवमिति मन्यन्ते। अद्य साक्षात्कारधारायां ते अस्माभिः सह अत्र देहल्यां समागताः। सन्दर्भेऽस्मिन् तेषां परिचयं दत्त्वा तैः सह अहं संवादं करोमि। श्रद्धेयाः आचार्य कुटुम्बशास्त्रिणः आन्ध्रप्रदेशस्य कृष्णातीरवासिनां पूर्वजानां मध्ये अध्यायीरूपेण जन्म प्राप्तवन्तः। तेषां परिवारः वैदिकः परिवारः। वेदाध्ययनमासीत्। बाल्ये एतेषामपि वेदाध्ययनम् अभूत्। तथैव संस्कृताध्ययनम् आरब्धं, शास्त्राध्ययनं कृतम्। आचार्यकुटुम्बशास्त्रिणां नैकेषु शास्त्रेषु महान् परिश्रमः। न केवलं वेदे, वेदांगेषु, साहित्यशास्त्रे, दर्शनेषु, अद्वैतवेदान्तशास्त्रे एवं संस्कृतशास्त्राणां नानामुखेषु तेषां पाण्डित्यं, तेन कारणेन तेषां बहुमुखं व्यक्तित्वं च। न केवलं प्रशिक्षणे, न केवलं शास्त्रेषु, प्रशासनेऽपि तेषां कौशलं सर्वविदितं। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालये, तदनु पाण्डिचेरी केन्द्रीय विश्वविद्यालये, राष्ट्रीय संस्कृत संस्थाने एवं अन्यास्वपि संस्थासु आचार्याणां सेवाकालः आसीत्। न केवलं भारते अपितु अन्ताराष्ट्रीय स्तरे अन्ताराष्ट्रीय संस्कृत समवायस्य अध्यक्षत्वमपि तैः 10 वर्षाणि निर्व्यूढम्। तेन कारणेन अन्ताराष्ट्रीय स्तरस्य महद् गौरवं तैः स्वयम् आसादितं, संस्थायाः कृते सम्पादितं। भारतस्य कृते एतादृशं गौरवं तैः अर्जितम्। अतएव अद्य तेषां सेवाम् अनुलक्ष्य भारतराष्ट्रपतिना तेषां कृते पद्मश्री बिरुदं प्रदत्तम्। एतत् राष्ट्रस्य गौरवं, राष्ट्रेण प्रदत्तं गौरवम्। अतः वयं सर्वे अत्यन्तम् आनन्दिताः, प्रमुदिताश्च। तेषां कृते स्वागतं व्याहृत्य अहं प्रथमं प्रश्नं मम जिज्ञासां तेषां पुरस्तात् उपस्थापयामि। नमो नमः आचार्याः। नमो नमः। एतस्मिन् साक्षात्कारे अहं जिज्ञासे, किम् अनेन पुरस्कारेण भवतां मनसि कः भावः समुत्पन्नः, तद्विषये भवन्तः किं कथयन्ति? मनसि तु एतादृशपुरस्काराणां प्राप्तिसमये हर्षितं भवति, हृष्टं भवति, प्रहृष्टं भवति।
अतः आनन्दस्य अनुभूयते। अपि च या काचित् सेवा संस्कृतमातुः चरणयोः बाल्यादारभ्य अद्यपर्यन्तं कृता, तस्याः सेवायाः किञ्चित् गणना जाता, स्वीकारो जातः इति भावना अपि मनसि समुत्पन्ना। तेन सह किञ्चित् दायित्वमपि मनसि आगतम्। एतादृश भारभूतपुरस्काराणाम् अलङ्करणानां प्राप्त्या मनसि कश्चन भारोपि जायते यत् एतादृश अलङ्करणस्य अनुरूपं जीवनम् अस्माभिः, अपि च शैक्षिकं जीवनं, व्यक्तिगतं जीवनमपि साधनीयं भवति इत्यपि सर्वदा एतान्यलङ्करणानि स्मारयन्ति इति मे विश्वासः। तेन कारणेन इतोपि काचित् प्रभूता सेवा करणीया इत्यपि मनसि प्रतिभातमासीत्। आचार्यः, एतत्तु भवताम् आदर्शभूतं वाक्यम् अस्मादृशानां कृते अनुकरणीयं भवति। परन्तु भवद्भिः यदिदम् अलङ्करणं सम्प्राप्तं तद् भवतां सेवायाः फलं। भवद्भिः कृतं यदस्ति तस्य फलरूपेण कृतं स्मर इति राष्ट्रेण इदं कृतं, भवद्भिः कृतं स्मृतम्। अतः राष्ट्रस्य गौरवं मन्ये। अहम् आदर्श शिक्षकस्य इदमेव दायित्वं भवति, आदर्श अध्यापकस्य इदमेव दायित्वं भवति, यत् प्राप्तं तदनुरूपं किञ्चित् पुनः करणीयम् इति यः सङ्कल्पः भवताम् अस्माकं कृते आदर्शभूतः भवतु। भवद्भिस्तु नैके पुरस्काराः प्राप्ताः, अद्य पद्मश्रिया अलङ्कृताः। पूर्वमपि भवतां वैदुष्यकारणेन नानामठाधिपतीनां तत्र सान्निध्ये भवद्भिः पुरस्काराः प्राप्ताः। स्मरामि अहं शृङ्गेरी शारदापीठस्य जगद्गुरूणां भारतीतीर्थस्वामिपादानाम् अनुग्रहोऽपि सम्प्राप्तः। तत्रैव भवद्भिः कञ्चित् कालं तत्र सेवायां स्थिताः। एवम् अन्येपि कञ्ची परमाचार्याणाम्, एवं जगद्गुरु मध्वाचार्यसंस्थानस्य विश्वेशतीर्थश्रीपादानामपि अनुग्रहः प्राप्तः इति अहं स्मरामि। तद्विषये भवन्तः एव कथयन्ति चेत् अस्माकम् आनन्दाय। मदीयसौभाग्यमेतत् यद् संस्कृतमातुः सेवाकारणेनैव, वेदमातुः संस्कृतमातुः निरन्तरसेवाकारणेन सर्वे एव अनेके मठाधीशाः, पीठाधिपतयः मयि प्रसन्नाः आसन्। तत्र कारणं मम व्यक्तित्वं यथा कथमपि भवतु, मया कृता वेदसंस्कृतसेवा, वेदविद्यायाः संस्कृतविद्यायाश्च सेवा प्रधानकारणं तत्र भवति। सत्यमुक्तं तत्र भवद्भिः यत् परमपूजनीयैः शृङ्गेरी दक्षिणाम्नाय श्री शारदापीठस्य पीठाधिपतिभिः, भारतीतीर्थमहास्वामिभिः अपि गणेशचतुर्थी, विनायकचतुर्थी सभायां वाक्यार्थप्रस्तुतिम् अभिनन्द्य मयि वात्सल्येन मह्यं सुवर्णाङ्गुलीयकप्रदानेन ते माम् अनुगृहीतवन्तः। तत् पुरस्कार, मठाधीशानां पुरस्कार, सर्वेषामपि पुरस्काराणां परम्परायाम् अहम् अग्रे एव तं पुरस्कारं स्मरामि। यतोहि अस्माभिः सर्वैः भारतीतीर्थमहास्वामिनः चलत्शारदास्वरूपाः पण्डितैः इदानीं ते अनुभूयन्ते। सर्वे विद्वांसस्तद्विषये जानन्त्येव। तेषां सन्निधौ मुखोद्घाटनमपि बहूनां क्लेशाय भवति। उद्घाटितमुखैरपि सपदि मुखं पिधातव्यमपि भवति। तादृश अप्रतिमं पाण्डित्यं तेषाम् आसीत्। अतः अहं नितरां भाग्यवान् अस्मि। काञ्ची कामकोटिपीठाधीश्वराणाम् आबाल्यं प्रायः 50 वर्ष अधिककालतः तेषाम् अनुग्रहपात्रमहं जातः।
तस्यां परम्परायामपि श्रीमन्तः परमपूजनीयाः जयेन्द्रसरस्वती श्रीचरणाः तथा तत् करकमलसञ्जाताः श्रीमन्तः परमपूजनीयाः शङ्करविजयेन्द्रसरस्वती श्रीचरणाश्च सम्भूय वेदान्तविशारदा इति बिरुदेनापि मां वर्धितवन्तः अनुगृहीतवन्तः। इदमपि एकमहं बहु अधिकं मन्ये, बहु मन्ये। विद्वत् स्वामिन्षु बहवः स्वामिनो भवन्ति, बहवः विद्वांसो भवन्ति। स्वामिपरम्परायां सन्न्यासिपरम्परायां प्रभूत प्रकाण्डविद्वांसः इति गण्यमानेषु भारतीतीर्थश्रीचरणाः यथा गण्यन्ते, तथा काञ्चीश्रीचरणाः यथा गण्यन्ते, तथा पेजावरश्रीचरणाः विश्वेशतीर्थश्रीचरणाः अपि गण्यन्ते। सर्वैरेव विद्वद्भिः तेषां सकाशेपि वाक्यार्थकरणं नाम साहसमेव, महाविदुषामपि साहसमेव। अन्ते ते सर्वं समन्वय्य प्रदर्शयन्ति। अनेकानि सुधामङ्गलानि तैः सम्पादितानि। आजीवनम् अध्ययन बोधन शिक्षण पद्धतौ ते सन्यासिनः सन्तोपि पीठाधिपतयः सन्तोपि जीवनं यापितवन्तः। तत्तादृशमहानुभावानामपि उडुपि पर्यायसन्दर्भे मया विद्वद्रत्नमिति एकं बिरुदं प्राप्तं तेषां हस्तात्। तदपि अहं बहु मन्ये। बहूनि सन्ति, बहु बिरुदानि बहुद्भिर्दत्तानि सन्ति, परन्तु एतत्त्रयमहं सर्वदा मनसि स्मरामि। अहं मन्ये एषा पुरस्कारपरम्परा महती वर्तते। आचार्याणां सेवाम् अनुलक्ष्य न केवलं मठाधिपतयः, नैकाः संस्थाः, नैके विश्वविद्यालयाः, अन्ततो गत्वा राष्ट्रपतिसम्मानेनापि आचार्याः सम्मानिताः। संस्कृतक्षेत्रे, विद्वत्क्षेत्रे विशिष्य प्रतिवर्षं विदुषां कृते एव राष्ट्रपतिना दीयमानः प्रमाणपत्रपुरस्कारः आचार्याणां कृते प्राप्तः। अतः वयं पुरस्कारपरम्पराम् अनुलक्ष्य तेषाम् अभिनन्दनमात्रं न क्रियते, अपि तु तेषां विद्वत्तया, तेषां सेवया च इमे पुरस्काराः प्राप्ताः। अतः तेषां विद्वत्ताविषये वयं चर्चां कुर्मः। यद्यपि लोके एतादृशाः दुर्लभाः भवन्ति, ये च स्वक्षेत्रे स्वशास्त्रे पाण्डित्यं स्वाध्यायप्रवचने च सम्पाद्य तदनु प्रशासनक्षेत्रेपि स्वकौशलं प्रतिपाद्य विश्रुताः सन्ति। विद्वत्त्वञ्च नृपत्वञ्च नैव तुल्यं कदाचन। वयं जानीमः विद्वान् सर्वत्र पूज्यते। अतः शास्त्रीपादाः विद्वत्त्वेन सर्वत्र पूजिताः। तेषां नृपत्वमपि प्रसिद्धमेव। तैः प्रशासनकार्यमपि कृतं, सहैव नीतम्। अतः अहं तेषु एवं भवतां सविधे प्रश्नं प्रष्टुमिच्छामि। भवद्भिः वृत्तिकालम् आरभ्य अध्यापनकार्यं स्वीकृतम्। अध्यापनकाले कुत्र कुत्र सेवा विहिता, तदनन्तरं कुलपतित्वं तावत् भवद्भिः न केवलं राष्ट्रीयसंस्कृतसंस्थानस्य मानितविश्वविद्यालयस्य, तदनन्तरं सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य, सोमनाथसंस्कृतविश्वविद्यालयस्य, एवम् अनेकेषां विश्वविद्यालयानामपि कौलपत्यं निर्वूढं। तद्विषये भवताम् अनुभवं किञ्चित् स्मृत्वा कथयन्ति चेत् वयम् अधमना भवेम। मातुः सरस्वत्याः सेवाकारणतः आदित आरभ्य अद्यपर्यन्तं मम सेवावृत्तिः निर्विघ्ना, यशस्विनी, अपि च सन्तोषदा आसीत्। तिरुपतौ आरब्धं? तिरुपतितः पूर्वमपि आरब्धं। यत्रैव अहं
चिट्टुगूडूरु संस्कृतकलाशाला संस्कृतमहाविद्यालयः इति मचिलीपट्टणम् इति आन्ध्रेषु एकनगरं वर्तते, सुप्रसिद्धं नगरं। तत् नगरपार्श्वे कस्मिंश्चित् ग्रामे चिट्टुगूडूरु नारसिंहसंस्कृतकलाशाला इति एका संस्कृतमहाविद्यालयः आसीत्। तत्रैव अहम् अलङ्कारशास्त्रं साहित्यशास्त्रम् अधीतवान्। आन्ध्रविश्वविद्यालयस्य अनुबन्धिनी सा कलाशाला आसीत्। कलाशाला इति वयम् आन्ध्रेषु व्यवहरामः, परन्तु महाविद्यालयः इति अद्यत्वे वदन्ति। स महाविद्यालयः आन्ध्रविश्वविद्यालयस्य अनुबद्धः आसीत्। तत्र अहं साहित्यविषयं स्वीकृत्य विद्याप्रवीणा इति MA समकक्षपरीक्षां पठितवान् तत्रैव। पठनानन्तरं तत्रैव अहम् अध्यापकोऽपि जातः इति कारणात् प्रथम अध्यापनकार्यं मया मातृसंस्थायां यत्राधीतं मया तत्रैव इदमपि एकं सौभाग्यं। इदमेकं सौभाग्यं। नारसिंहसंस्कृतमहाविद्यालये मम गुरुचरणानां चरणसन्निधौ एव अध्यापनमपि न केवलम् अध्ययनम् आरब्धम्, अपि तु अध्यापनमपि तैः सहैव आरब्धम्। 4 वर्षाणि तत्र अहं साहित्यविद्याम् अध्यापितवान्। तावता राष्ट्रीयसंस्कृतसंस्थानस्य अद्वैतवेदान्ते तेषु व्याख्यातृपदे प्रकटनमागतं। शासकीयं पदमिति कृत्वा अहं तत्र आवेदनमकरवम्, चितोऽपि अभवम्। प्रथमं मां पुरीस्थ केन्द्रीयसंस्कृतविद्यापीठं, तेषु दिवसेषु राष्ट्रीयसंस्कृतसंस्थानस्य अधीने विद्यमानपरिसराः केन्द्रीयसंस्कृतविद्यापीठनाम्ना प्रथिता आसन्। अतः पुरीस्थ श्री सदाशिव केन्द्रीयसंस्कृतविद्यापीठे अद्वैतवेदान्ते शासकीयसंस्कृतव्याख्यातृपदेन सेवाम् आरब्धवान्। तदनु निवृत्तिपर्यन्तं संस्थानस्यैव अहं सेवकः आसम्। मध्ये बहूनि पदानि आगतानि गतान्यपि। श्रुतं मया पाण्डिचेरी केन्द्रीयविश्वविद्यालये अपि आचार्यत्वं। तत् सत्यं, परन्तु ततः पूर्वं पुर्यां कञ्चित् कालमेव, प्रायः 1 वर्षमपि नाहम् अभवम्। पुरीतः तिरुपतिं प्रति स्थानान्तरितः आगतवान्। तिरुपतौ मया प्रायः 11 वर्षाणि अथवा 12 वर्षाणि अध्यापितानि। महान् कालः तिरुपतावेव अहं कुटुम्बशास्त्री इति गण्यमानः कश्चित् विद्वान् सम्पन्नः। यतोहि विदुषां समवायः ताताचार्याः आसन् इति श्रूयते। श्रीमन्तः चतुर्तन्त्रिणः, सर्वतन्त्रस्वतन्त्राः, प्रातस्मरणीयाः, पद्मभूषण बिरुदाञ्चिताः रामानुजताताचार्यमहाभागाः अस्माकं विभागस्य अधिपतयः आसन्, ज्येष्ठाः आसन्। अपि च कन्दाळवेङ्कटरामकृष्णमाचार्यमहाभागाः अपि आसन्। प्रोफेसर् यू शङ्करभट्ट इति तेषां नाम अद्वैतवेदान्तं स्मरणीयम्। एवं वी स्वामिनाथन् इति उत्तमः प्रकाण्ड मीमांसकः, वेदान्ती, वैयाकरणस्य बहुमुखप्रज्ञाशालिनः पण्डिताः आसन्। इतरेपि बहवः पण्डिताः तेषु दिवसेषु आसन्। तेषां समवाये किञ्चित् आत्मनः अपि सत्तामहं प्रकटयितुं शक्तः आसं। तिरुपतावेव विद्यमानस्य मम प्रायः 8 वर्षीयसेवानन्तरम् अथवा ततः किञ्चित् पूर्वमेव 87 इति मन्ये 87तमे वर्षे प्रवाचकपदं मया उपलब्धं। रीडर् इति तेषु दिवसेषु कथ्यमानमासीत्। अद्यत्वे असोसियेट् प्रोफेसर् इति कथयन्ति। तत्पदमपि मया तिरुपतावेव प्राप्तमस्ति। तदानीं तिरुपतिविद्यापीठं मानितविश्वविद्यालयः अभवत् प्रथमम्। अनन्तरं पुनः इदानीं राष्ट्रीय सेण्ट्रल् यूनिवर्सिटि, राष्ट्रीयविश्वविद्यालयरूपेण सम्पन्नम् अभवत्। परन्तु यावदहं तिरुपतौ आसं तावत् मानितविश्वविद्यालयस्य प्राप्तिः सम्पूर्णरूपेण, नाम आधिकारिकरूपेण न जाता। तस्मिन् कालखण्डे पाण्डिचेरी सेण्ट्रल् यूनिवर्सिटि मध्ये एक प्रोफेसर् पदम् आगतं, प्रोफेसर् एण्ड् हेड् आफ् द डिपार्ट्मेण्ट् इति।
प्रतीक्षया न गतवान्, एवमेव आवेदनं तु कृतवान् एव। कृत्वा तत्र गमने मम चयनं जातं पुनः। तदा अहं प्रवाचको भूत्वा वर्षद्वयमपि न जातं। तावता अहम् आचार्यत्वं प्रोफेसर् पदमेव प्राप्तवान् अस्मि सेण्ट्रल् यूनिवर्सिटि मध्ये। अतः 40 वयस्तत्र नासीत्। अतः तदानीम् आरभ्य भवतां प्रोफेसर् वी कुटुम्बशास्त्री प्रोफेसर् वी कुटुम्बशास्त्री इति 25 वर्षाणि यावत् अहं प्रोफेसर् आसम्। बहवः सन्ति तादृशाः, तेषु एषोपि एकः। तत्र 10 वर्षाणि पाण्डिचेरी सेण्ट्रल् यूनिवर्सिटि मध्ये प्रोफेसर् एण्ड् हेड् आफ् द डिपार्ट्मेण्ट् रूपेण कार्यं कुर्वाणः सेवामकरवं। तावता राष्ट्रीयसंस्कृतसंस्थानस्य निदेशकपदे मम नियुक्तिः जाता। तदपि 49 वर्षे 49th इयर् मध्ये एव अहमत्र निदेशको भूत्वा राष्ट्रीयसंस्कृतसंस्थाने आगतः। यदा राष्ट्रीयसंस्कृतसंस्थानं मानितविश्वविद्यालयः नासीत्, सोसैटि इत्यरूपेणैव आसीत्। तदनु मन्ये वर्षत्रयम् अथवा सार्धवर्षत्रयं गतं। तदा मन्त्रालयेन राष्ट्रीयसंस्कृतसंस्थानस्य मानितविश्वविद्यालयत्वस्तरः दत्तः। तत्रापि भवतां महद्योगदानमस्ति इति अहं योगदानं तु कार्यकरणं यस्मिन् पदे वयं वर्तामहे तस्य पदे स्थित्वा यद्यत् करणीयं तत् कार्यं त्रिकरणशुद्ध्या मनसा वाचा कर्मणा विना आलस्यं प्रयासकरणं तु अस्माकं धर्मः। स्वधर्मं पालितवान् अहं, बहु किमपि न कृतवान्, स्वधर्मं सम्यक् अनुष्ठितवान् इति वक्तुं शक्यते, तावदेव। तदानीं तत्र कः शिक्षामन्त्री आसीत्? शिक्षामन्त्रिणः तदानीम् आसन् मुरली मनोहर जोशी महाभागाः। NDA 1 आसीत्, वाजपेयी महाभागानां शासनमासीत्, अटल बिहारी वाजपेयी महोदयानां शासनमासीत्। तत्र मुरली मनोहर जोशी महाभागाः ते स्वयं प्रकाण्डसंस्कृतविद्वांसः, अतीव संस्कारशालिनः। तेषां स्थितिकारणात् आनुकूल्यं तस्य सम्पन्नं, परन्तु मया प्रयासः कृतः इति तु सत्यम्। एका कथा इदानीं तत्र किं जातमिति आन्तरं विषयं वक्तुं शक्नोमि न वा न जानामि, परन्तु कथयामि। सम्पन्नं तु तथैव, सत्यं तु तदेव, सत्यं तु कथनीयम्। एका विशिष्टा समितिः आरचिता, यस्याः समितेः TN चतुर्वेदी महाभागः अध्यक्षः आसीत्। ते राज्यपालः आसन्। राज्यपालासनन्तरं काग् अपि आसीत्, अकौण्टेण्ट्, एवं सत्यं, CAG अपि आसीत् इति मन्ये। अतीव प्रसिद्धास्ते मण्डनमिश्र महाभागाः, उपाध्याय वाचस्पति उपाध्याय महाभागाः, KPA मीनन् महाभागाः, पञ्चमुखी महाभागाः मन्ये आसन्। तदानीं KPA मीनन् तु आसन्, ते चान्सलर् आसन्। अन्ये च बहवः तत्र मत्तः बहुज्येष्ठाः आसन् विशिष्य। परन्तु प्रस्तावः कः आसीत् इत्युक्ते, डीम्ड यूनिवर्सिटि प्रयासः इत्युक्ते भगवता तत्र प्रेरणा मम तत्र प्राप्ता। विश्वविद्यालयद्वयस्य केन्द्रीयसंस्कृतविश्वविद्यालयत्वेन परिणमनविषये चर्चार्थं सा समितिः घटिता आसीत्। अहं तत्र सभ्यः नासं, परन्तु पूर्वदिने सायं मम टेलिफोन् द्वारा आमन्त्रणं जातं, भवान् उपस्थितो भवतु। अत्र निदेशकः आमासं। केवलं दिनद्वयाद्वा दिनमेकस्मात् पूर्वं वा मयापि उपस्थातव्यमिति ज्ञातं। का समितिः, के वर्तन्ते किमपि न जानामि। गतवान्, सर्वान् दृष्टवान्। बहु विस्तृतचर्चा अभवत्। यस्मादहं सभ्यः नासं तस्मादहं मुखमेव नोद्घाटितवान्। परन्तु मम सौभाग्यात् सचिवमहाभागः अन्ते कुटुम्बशास्त्री किं चिन्तयति इति माम् अपृच्छत्। तावत्पर्यन्तं मूकः अहमासम्। तदानीम्
अहम् उक्तवान् अहम् अभिनन्दामि, नूनम् एतत् कार्यम् अवश्यं भवेत्, सर्वतोमुखभावेन हृदयेन अहम् अवश्यं कामये, इच्छामि, प्रार्थये च। यदर्थं एषा समितिः सम्पन्ना तत् ससङ्कल्पः शिवसङ्कल्पः अवश्यं भवेत् इत्युक्त्वा यस्मादहं संस्थानस्य निदेशकः मया किञ्चित् आवेदनीयमिति किञ्चित् अन्यदपि टीकाटिप्पणीं कृतवान्। एतावन्मात्रम् उक्त्वा तूष्णीं भवितव्यमासीत्, परन्तु अहं निदेशकः, ममापि संस्थानस्य पुरोगतिविषये मया चिन्तनीयं। तदानीम् अहम् एकं तत्त्वम् उक्तवान्। तिरुपतिस्थ केन्द्रीय संस्कृतविद्यापीठस्य दिल्लीस्थ लाल् बहदूर् संस्कृतविद्यापीठस्यापि एकस्मिन् समयखण्डे मातृसंस्था आसीत् राष्ट्रीयसंस्कृतसंस्थानं। मातरं परित्यज्य द्वयोः पुत्र्योः डीम्ड् यूनिवर्सिटी इति व्यवस्था पूर्वमेव शासनेन कृता वर्तते। इदानीं चिन्तनं प्रवर्तते केन्द्रीयविश्वविद्यालयोपि भवतु इति शिवसङ्कल्पः, परन्तु संस्थानस्य विषये संस्थानं तु तथैव विस्मृतं सर्वैः। शासनस्य एतत् प्रीमियर् बाडी इति स्वयं भवन्तः प्रस्तुवन्ति, लिखन्ति च, संस्थानेनापि किञ्चित् विषये चिन्तनीयमिति न इति एकं प्रस्तावम् अकरवम्। अन्यदेकं, तस्मिन् समये महती काचित् आपत्तिः संस्थानेन प्राप्ता। ताम् आपत्तिमहं सचिवसकाशे सर्वेषां सकाशे स्थापितवान्। केरलतः एक हैकोर्ट् केस् आसीत्। कथं भवान् परीक्षां कृत्वा उपाधिं दातुम् अर्हति, कथं भवान् संस्थानम् अर्हति इति चालेञ्ज् आसीत्। तत् चालेञ्ज् अपि अहं प्रस्तुतवान्। प्रस्तुत्य एतादृशक्लेशसन्दर्भे वयं चलामः, अतः संस्थानविषयेपि एषैव समितिः किञ्चित् चिन्तयतु इति अहं सविनयं तत्र आवेदितवान्। मम वचनानि इतरे सर्वे, अनन्तरं सर्वं किमपि जातं, सभा समाप्ता। तस्मिन्नेव सभा विघटनसमनन्तरं सेक्रेटरी महोदयः मां पुनरेकवारं प्रकोष्ठे आहूय वार्तालापम् अकरोत्। सर्वं न वक्तव्यं, किन्तु अन्ते उक्तवान्, आङ्ग्लभाषाम् आश्रित्य उक्तवान्, I need your application within 15 days and I shall see that by the end I need your application for deemed university status within 15 days इति आज्ञाप्य मां प्रैषयत्। अहमागत्य दिवारात्रम्, अत्र किमपि नासीत्, नाम भवद्भिरपि कृषिः कृता इत्युक्तं खलु, योग्यपत्राणि यथा प्रस्तोतव्यं तदर्थं तथा अत्र सामग्री सम्यक् सिद्धा नासीत्। एवमेव आसीत्, कोऽपि न चिन्तितवान्। परन्तु मम अधिकारिणः बहु समर्थाः। दिवारात्रम् उपविश्य तैः सह 15 दिने मया अप्लिकेशन् डीम्ड् यूनिवर्सिटी कृते स्थापितं। तदानीम् अहं सेक्रेटरी सचिवमहोदयेन साकम् एकं वचनम् उक्तवान्, इदानीम् उद्घाटयामि, रहस्योद्घाटनं करोमि, चिन्ता नास्ति, यज्जातं तज्जातं। स्पष्टम् उक्तवान्, अहं डीम्ड् यूनिवर्सिटी नेच्छामि। यदि भवन्तः संस्थानं वर्धयितुम् इच्छन्ति, केन्द्रीय संस्कृत विश्वविद्यालयं कुर्वन्तु संस्थानं सम्यक् इति मया स्पष्टमुक्तं। कारणमुक्तं तत्र, न केवलं स्पष्टमुक्तं, परन्तु मम वचनस्य सपोर्ट् अपि मया तेषां मनसि स्थापितं। पश्यन्तु, 70 अनुबन्धसंस्थाः इदानीं मया सह वर्तन्ते, अफिलियेटेड् कालेजेस्। यद्यहं डीम्ड् यूनिवर्सिटी भवामि, अफिलियेटेड् महाविद्यालयाः भवितुं नार्हन्ति। तेषाम् इदानीं का गतिः? मिड् स्ट्रीम्, वेर् शल् ऐ ड्राप् दम् मिड् स्ट्रीम्, वेर् शल् ऐ ड्राप् दम् इन् मिड् स्ट्रीम् इत्येव मया इदमेव वाक्यं सेक्रेटरी महोदयम् उक्त्वा, अतः भवन्तः कृपया किमपि कर्तुं तु इच्छन्ति तर्हि साक्षात् सेण्ट्रल् यूनिवर्सिटी एव कुर्वन्तु। प्रस्तावोऽपि द्वयोः वर्तते, ममापि भवतु, त्रयाणामपि भवतु इति मया सम्यक् तर्कः प्रदर्शितः।
अवगतस्तर्कः सत्यं भवान् वदति बहु उत्तम सचिवमहोदयाः आसन् महाराज कृष्ण काव् महाभागाः आसन् सीनियर् आसीत् परन्तु तैरिदमुक्तम् एतत्तु मम हस्ते वर्तते तत् भवान् अर्हति केन्द्रीय संस्कृत विश्वविद्यालयो भवितुं भवतः भवान् तदर्थं समर्थः भवान् नाम संस्थानं समर्थं वर्तते अवश्यं भवेदेव परन्तु तदकृते पार्लमेंट कमिटी लोकसभा अनन्तरं बहु वर्तते बहूनि पदानि सन्ति कुत्र किं भवति इत्यहम् आश्वासनं दातुं न शक्नोमि अतः प्रथममहं डीम्ड यूनिवर्सिटी स्टेटस् दापयामि इदं स्वीकरोतु पुनः केन्द्रीय संस्कृत विश्वविद्यालय कृते प्रयत्नम् आरभताम् इति उपदेशमपि मह्यम् अकरोत् द्वितीयदिनादारभ्य तमपि प्रयत्नम् करोतु इति स्वयम् उक्तवन्तः सम्यक् भवतां प्रयासेन राष्ट्रीय संस्कृत संस्थानं स्वविद्यापीठैः सहितं मानित विश्वविद्यालय स्थानं प्राप्नोत् तेन कारणेन संस्थानस्य मानित विश्वविद्यालयस्य उपाधि विभूषिताः छात्राः राष्ट्रस्य सर्वेषु विश्वविद्यालयेषु स्थानमपि प्राप्तवन्तः न केवलम् उपाधेः विशेषः अपि तु संस्थानस्य कारणेन नाना कार्याणि अभूवन् 5 वर्षेषु अनन्तरं कुलपतित्वेन भवन्तः अत्र सेवां कृत्वा अनन्तरकालेपि मानित विश्वविद्यालयत्वेन अनुसूचतया कार्यं कुर्वाणेन संस्थानेन अधुना केन्द्रीय विश्वविद्यालयत्वं प्राप्तमेव यतः प्रायशः 12 वर्षानन्तरं तदानीं बीजं बिन्दु पताका अनन्तरं पञ्च अवस्था भवन्ति खलु बिन्दु पताकाख्य प्रकरी कार्यलक्षणाः इति तत् इदानीं सम्पन्नं न केवलं तत्र अन्यदेकं काठिन्यम् अत्र भवतां संवादे उद्भूतं बीजं अधुना केन्द्रीय संस्कृत विश्वविद्यालय रूपेण वर्तते इति नितान्तं हृष्यामि न केवलम् अन्यः क्लेशः आगतः यथा मया प्रतीक्षितं यथा च सचिवमहासकाशे मया तर्कः स्थापितः तथैव अभवत् डीम्ड यूनिवर्सिटी तु तस्मिन् मासत्रये अस्य एतत् सञ्चिका समापनीया इति उल्लेखपूर्वकं प्रेषितवान् सेक्रेटरी महाभाग अत एव राष्ट्रीय डीम्ड यूनिवर्सिटी स्टेटस् कृते इतरत्र द्वयोः स्थलयोः वर्षद्वयाधिककालः प्रसङ्गरूपेण गतः प्रयत्नरूपेण मासत्रये अस्माभिः कार्यं डीम्ड यूनिवर्सिटी जातं सचिवमहोदयस्य कृपया मन्त्रिमहोदयानाम् अनुग्रहेण मुरलीमनोहर जोशी महाभागानाम् अनुग्रहेण परन्तु काठिन्यं यथा प्रतीक्षितम् आगतं 70 महाविद्यालयानां डी एप्लिकेशन् करणीयमासीत् मया कविकुलगुरु कालिदास संस्कृत यूनिवर्सिटी सकाशेपि आगतवान् भवन्तः आसन् वा चान्दे प्रोफेसर् चान्दे आसीत् राजेन्द्र मिश्र महाभागाः आसन् सम्पूर्णानन्दे अनयोर्द्वयोः अखिल भारत अफिलियेशन् सामर्थ्यमस्ति इति कृत्वा तौ द्वौ मया उपसर्पितौ महान् प्रयासः कृतः सर्वेषाम् अस्माकं महाविद्यालयानां तत्र अफिलियेशन् दापयित्वा अहं डीम्ड यूनिवर्सिटी स्वीकृतवान् प्रथमं मत्सकाशे ये सन्ति ऐ डिड् नाट् लीव् दम् इन् द मिड् स्ट्रीम् प्रयासः कृतः इत्युक्ते एतादृशप्रयासः एव मया कृतं यत् कार्यं करणीयं तत् कृतम् उभौ एतौ इतरे च तत्तत् प्रान्तीय महाविश्वविद्यालयेषु तत्तत् स्थानीय महाविद्यालयानाम् अनुबन्धार्थं मया व्यूहरूपेण सर्वे प्रार्थिताः ते सर्वे मयि कृपया अनुगृहीतवन्तः स्मरामि तेषाम् उपकारं झटिति अफिलियेशन् दत्तवन्तः एकत्र परन्तु मया न विश्रान्तं कथं मत्सकाशतः 70 महाविद्यालयाः गच्छन्ति अहं रात्रौ सुखनिद्रां करोमि अवशिष्टं किं वर्तते मत्सकाशे इति कृत्वा मया उक्तं वस्तुतः डीम्ड यूनिवर्सिटी तत् समितावपि बहु उक्तं मया अहं गणाङ्कान् सर्वान् स्वीकृत्य गतवान्
मम सकाशे एतावन्तश्छात्राः सन्ति तयोर्द्वयोः सर्वं डेटा तस्मिन् समितौ अहम् उक्तवान् 11 परिसराणि सन्ति तदानीमपि आसन् खलु अस्माकम् अतः अहं ज्येष्ठः इति स्थापितवान् अत एव तथा झटिति अभवत् परन्तु तत्सर्वं मम करणीयं कुत्रापि आग्रहेण न मम यत् कर्तव्यं तदेव मया कृतम् अनन्तरं पुनः मन्त्रिमहोदयान् पुनः सचिवमहोदयान् पुनः UGC चेर्मन् महोदयस्य सकाशे गत्वा पुनः प्रयासः आरब्धः एते सर्वे इतो गताः तत्र क्लेशम् अनुभवन्ति विद्यार्थिनां सिलेबस् इत्यादिकं भिन्नभिन्नम् अभवत् ते समञ्जनं न जायमानं वर्तते कश्चन उपायः भवद्भिरन्वेषणीयः इति आवर्षं बहु प्रयासम् अकरवम् अहमद्य वक्तुं शक्नोमि डीम्ड यूनिवर्सिटी एक्ट मध्ये वर्तते अफिलियेशन् न भवेदिति परिवर्तनं न कृतम् एज ए स्पेशल केस केवलं राष्ट्रीय संस्कृत संस्थानम् एकमेव तादृशमासीत् यत्र पुनः अफिलियेशन् अधिकारः दत्तः परन्तु ये पूर्वतः सम्बद्धाः ये महाविद्यालयाः ते एव अनुवर्तनीयाः नूतनतया सम्बन्धता न भवद्भिर्दातव्या इति नियमपूर्वकं पुनः अहम् अनुगृहीतः UGC द्वारा एज ए स्पेशल केस नाम कुतः विद्यार्थिनां सङ्कटम् एज ए स्पेशल केस इति केवलं किमपि न विद्यार्थिनां क्लेशं मनसि कृत्य तदनु पुनः सर्वे एते पुनः सम्पूर्णानन्दतः कविकुलगुरुतः इतस्ततः यत्र यत्र गताः यत्र यत्र समञ्जिताः ततः पुनः आनीय संस्थाने मया संस्थापिताः इदमेकं विशिष्टकार्यम् एतत् ज्ञातं यत् राष्ट्रीयसंस्कृतसंस्थानस्य केवलं स्तरवर्धनं नास्ति परन्तु तेषां स्तरीयः यः सम्बन्धः सोऽपि भवद्भिः रक्षितः अद्य राष्ट्रीयसंस्कृतसंस्थानं विश्वस्य भाषाविषयकविश्वविद्यालयेषु न केवलं महान् विश्वविद्यालयः अपि तु गरीयान् अपि विश्वविद्यालयः बृहत्तमः विश्वविद्यालयः इति यत् या प्रसिद्धिरस्ति सा प्रसिद्धिः भवद्भिः आनीता अतः तत्र वयं इतिहासं ज्ञात्वा इतोपि वयम् उपकृताः जाताः तत्र अहम् इतोपि किञ्चित् ज्ञातुम् इच्छामि एकत्र संस्थानस्य विश्वविद्यालयत्वप्राप्तिः संस्थानस्य सेवाकाले भवद्भिः केचन विशेषाः सम्पादिताः तस्मिन् काले अहं जानामि जनाः कथयन्ति लोके संस्कृतं प्रसारयितुं संस्कृतभारत्याः महद्योगदानं तत्र सम्भाषणसंस्कृतमुखेन सरलसंस्कृतमपि संसाद्य तद्वारा संस्कृतस्य प्रसाराय भवतामपि तत्र महान् सहयोगः प्रदत्तः इति इतिहासे जनाः कथयन्ति स्मरन्ति च तत्र अद्यापि प्रथमदीक्षा द्वितीयदीक्षा इति क्रमेण लोके सामान्यजनानामपि संस्कृतं पाठयितुं भवद्भिः या व्यवस्था कृता तस्याः विषये भवन्तः किमपि कथयन्ति चेत् उत्तमम् तत्र विषये भवन्तः एव अधिकं जानन्त्यपि तथापि मन्मुखेन यदि श्रोतव्यं तर्हि कथयामि अहम् आदितः एव संस्कृतभारत्याः एकः सेवकः यस्मिन् प्रथमदिनादारभ्य संस्कृतभारतीसंस्थायाः अहं सेवकः आसम् मम तत्र सह उद्यमिनः अपि बहवः तैः सह सम्भूय बहुविधानि कार्याणि तिरुपतौ प्रायः आरभ्य तिरुपतिसमये तिरुपतौ यदा अहम् आसम् तदा आरभ्य पाण्डिचेरी मध्ये अनन्तरमपि अनुवर्तमानम् आसीत् संस्थानं यदा डीम्ड यूनिवर्सिटी जातम् इदानीं व्यवस्थाविषयकक्लेशाः यदा निर्गताः एक स्तरः प्राप्तः अस्माभिः तदनु कथं वर्धनीयम् इति शास्त्रसंस्थानस्य प्रमुखं कार्यं शास्त्रसंवर्धनं तदर्थं 10 परिसराः तेषु मन्ये 11 वा 12 वा आसन् मम कार्यकाले 10 परिसराः तत्तत् कार्यं कुर्वन्ति स्म शिक्षाशास्त्रमिति एकं विशिष्टकार्यक्रमः आदितः आसीत् सम्यक् तत् वर्धते स्म
तत्रापि परीक्षासु मया बहु परिवर्तनं तु निश्चयेन कृतमासीत्। किन्तु जनसामान्येनापि संस्कृतं यदा पिरमिड् मध्ये भूमौ अधिकसंख्यया यदि बहवः संस्कृतं पठन्ति तदनु केचन अग्रे अग्रे संस्कृतं पठित्वा अन्ते अवशिष्यन्ते 10 वा 100 वा 200 वा 1000 वा जनाः। यदि उपरिष्टात् सहस्रं जनाः संस्कृतस्य उच्चस्तरीयाध्ययनं कुर्युः इति प्रतीक्षा, तर्हि भूमौ आदौ लक्षाधिकजनाः भवेयुरेव। संस्कृतस्य तु संस्कारः तेषु भवेत्, अपि च जनसामान्ये संस्कृतं नेतव्यम् इति कारणद्वयेन संस्कृतभारत्याः साहाय्येन, पूर्णसाहाय्येन अहम् उपसर्पितवान् संस्कृतभारतीम्। अहं कार्यं कर्तुमिच्छामि तदनुरूपं। ते के आसन् तत्र? परन्तु भवद्भिः सहयोगः करणीयः। तदानीम् अखिलभारतीयसङ्घटनमन्त्री मान्य पद्मश्री चमू कृष्णशास्त्री आसीत्। तदानीम् अध्यक्षः मन्ये चान्दकिरण सलूजा महोदय न, तदनन्तरं सलूजा महाभागः न, परन्तु इतरे आसन्। तत्र जनार्दन हेगडे महोदयः, हेग्डे ते सर्वे कार्यकर्तारः। इदानीम् अध्यक्षविषये अनन्तरं किञ्चित् क्षणानन्तरं कथयामि। परन्तु एते कृष्णशास्त्रीमहोदय एव तत्र प्रमुखः आसीत्। मम सौभाग्येन सः महोदयः दिल्ल्यामपि आसीत्। तेषु दिवसेषु बेङ्गळूरु हेड् क्वार्टर्स् परित्यज्य दिल्लीं प्रति प्राप्तः आसीत् सः। तेन आवयोः संवादः मैत्री च अभवत्। तेन अहम् एकप्रकल्पनाम् अकरवम्। चालेञ्ज् किं वर्तते, संस्कृतसम्भाषणवर्गेषु शिक्षको भवति। शिक्षको भूत्वा 10 दिनेषु 20 घण्टासु कतिपयवाक्यानि उच्चारयितुं स्वयं वक्तुं, न तु शुकवत् रटनं कर्तुं, किन्तु स्वयं वाक्यं निर्माय वक्तुं समर्थाः क्रियमाणाः आसन्। संस्कृतभारतीकार्यविषये श्रीमन्तः अध्यक्षाः अपि आसन्। इदानीमपि उपाध्यक्षरूपेण कार्यं करोमि। उपाध्यक्षरूपेण इदानीमपि वर्तन्ते इति कृत्वा अतः भवत्सकाशे अधिकं न वक्तव्यं। परन्तु मम ಚಾಲೆಂಜ್ किम् आसीत्, अहं किम् उक्तवान्, एकं महाजनार्दनादयः अपि तत्र समितौ आसन्। अहम् एकाकी किमपि कार्यं न साधितवान्। प्राशासनिककार्येषु मम सहयोगिनः अधिकारिणः आसन्, शैक्षिकविषयेषु मम सहयोगिनः आसन्। सम्भूयकारिता एव सर्वत्र मम बलं वर्तते। एकाकिना किमपि कर्तुं न शक्यते अपि। अतः पुनः समितिमेकाम् आरच्य, यत्र कृष्णशास्त्रीमहोदयोपि मार्गदर्शकः आसीत्, विशेषरूपेण जनार्दन हेग्डे महाभागः, अनन्तरम् इतरेपि बहवः तत्र सङ्गताः आसन्। अहमुक्तवान्, शिक्षकं विना, भाषान्तरप्रयोगं विना स्वाध्यायसामग्री स्वयं शिक्षणीयं संस्कृतं जनैः। यदि इदं वयं साधयामः तर्हि संस्कृतं बहु विस्तृतरूपेण वर्धितं भवति इति मम यः स्वप्नः आसीत्, तं स्वप्नं तेषां सकाशे। परन्तु प्रथमं तु किञ्चित् सर्वेषामपि तत्र योग्यः परिस्पन्दः नासीत्। यतोहि शिक्षको भवति चेत् कथमपि साधयितुं शक्यते इति सम्भाषणवर्गद्वारा सिद्धम्। अहं किमुक्तवान्, इदानीं वयं किञ्चित् दूरम् आगताः। पूर्वं संस्कृतं कठिनमिति न पठन्ति स्म। इदानीं वयं 10, 15, 20 दिनेष्वेव सर्वं तेषां मुखतः किञ्चित् किञ्चित् संस्कृतं शिक्षयन्तः स्मः, अनन्तरं वर्धयिष्यामः। परन्तु इदानीम् अनन्तर ಚಾಲೆಂಜ್ किं वर्तते, शिक्षकं विना इदं साधनीयं कथम् इति। तदानीं तैः सर्वैः सम्भूय काचित् प्रक्रिया आरब्धा, यत्र चित्राणां साहाय्येन हिन्द्यादि इतरभाषा प्रयोगं विना संस्कृतमाध्यमेन संस्कृतशिक्षणसामग्री काचित् निर्मिता, यस्याः सामग्र्याः संस्कृतस्वाध्यायः इति। तत्रापि 5 सोपानानि प्रकल्पितानि। प्रथम आरम्भस्तरे प्रायः
प्रथमशिबिरं प्रथमवर्गः द्वितीयवर्गः इत्यनयोः सम्मिलितरूप सिलबस् एव प्रथमदीक्षायां वर्तते, द्वितीयदीक्षायामपि। तावता व्यवहारे कुशला भवन्ति। व्यवहारे कौशलप्राप्तेरनन्तरं संस्कृतभारती यत् कार्यं न करोति स्म तेषु दिवसेषु तत्कार्यं मया आरब्धं, यत् वाङ्मयप्रवेशमपि तं कारयामः इति। तृतीयस्तरतः रामायणशिक्षणं, रामायणमेव सरलतमं काव्यमिति कृत्वा तस्य प्रथमसर्गं स्वीकृत्य सामग्री निर्मिता। अनन्तरं चतुर्थस्तरे किञ्चित् ततोपि प्रौढसामग्री, पञ्चमस्तरे परिष्कृत अत्यन्त उत्तम प्रौढस्तरीयसंस्कृतशिक्षणस्य व्यवस्था कल्पिता। एतदनुरूपतया 5 स्तरेषु शिक्षणसामग्री निर्मिता इत्येव न, संस्कृतभारत्याः सहयोगेन काश्मीरतः कन्याकुमारीपर्यन्तं सहस्राधिक अनौपचारिकसंस्कृतशिक्षणकेन्द्राणि आरब्धानि। तत्र सर्वत्र मन्त्रिमहोदयानां प्रशासनस्य आनुकूल्यं मम आसीत्। महान् एकस्मिन् समये 50,000 पुस्तकानि मुद्रितान्यस्माभिः। 1 प्रिंट मध्ये 50,000 संस्कृतग्रन्थाः। महदभियानं। तस्य स्थापनार्थं गोडौन् नासीत्। किं करणीयं, मुद्राप्यन्ते, कुत्र स्थापयामः? अनन्तरं कल्पना आगता, एतत् शिबिरेषु ट्रक्स् द्वारा सामग्री साक्षात् शिबिरं प्रति प्रेषिता। अनौपचारिकशिबिराणि आरब्धानि, साक्षात् तत्र पोस्ट विथौट् कीपिंग एनीवेयर वी हैव ट्रांसफर्ड ऑल द बुक्स, वी ट्रांसमिटेड ऑल द कॉपीज टू द कंसर्न्ड 1000 and odd centers with great effort, and that व्यूह रचना, implementation, पैकिंग सर्वोपि भारः स्वीकृतः। अपि च मुद्रकायापि सभारः दत्तः, भवानेव पैकिंग कृत्वा प्रेषयेदिति। स तथैव प्रेषितवान्। विथौट् गोडौन् वी हैव प्रिंटेड ट्रक लोड ऑफ संस्कृत बुक्स एंड ट्रक लोड ऑफ संस्कृत बुक्स हैव बीन डिस्टर्ब्ड। अत्र सर्वत्र सम्भूयकारिता एव। अहं दर्शकान् कथयितुम् इच्छामि। एतद् अभियानकाले या स्वाध्यायसामग्री निर्मिता, प्रशिक्षणकार्यं सहस्राधिककेन्द्रेषु आरब्धम्। अधुना वटवृक्ष इव विस्तृतः। तेन अभियानेन 20,00,000 संस्कृतं पाठिताः। अधुना केन्द्रीय संस्कृतविश्वविद्यालयद्वारा तस्याः एव सामग्र्याः परिष्कृतं रूपम् अभिनवदीक्षासरणिरूपेण समानीतं वर्तते। अतः अहं मन्ये श्रीमद्भिः आचार्यैः आरब्धम् इदं कार्यम् अधुना अतिविस्तृतं महत्त्वपूर्णं कार्यं फलरूपेण जातमिति अहं भवतः सर्वान् निवेदयितुम् इच्छामि। अस्मिन् कालेपि प्रायशः IIT, IIM इत्यादि संस्थानेषु 10,000 छात्राः नित्यं संस्कृतं, तत्र पूर्वं तावत् अनौपचारिकरूपेण आसीत्, इदानीम् औपचारिकरूपेणापि अस्याः सामग्रेः विनियोगः जायमानः अस्ति इत्यपि अहं निवेदयितुम् इच्छामि।